श्रीगणेशकवचम्। ॐ गणगणपतये नमः। ऐषोति चपलो दैत्यान् पाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्या नानाविद्या दुष्टा साधु देवद्रुमः कलाः। अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बुद्धमर्हसि। ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगो। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं। द्वापारे तु गजाननं युगभुजं रक्तताङ्गराङ्गविभुं। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकशिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रुयुगं तु महोदरः। नयने बालचन्द्रस्तु गजास्यश्चोष्टपाल्यवौ। जिह्नां पातु गजक्रीड चुम्बुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणोपाशपाणिस्तु नासिकां चिन्तितार्दतः। गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः। स्कन्दौ पातु गजस्कन्दः स्तने विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरशुभः। लिङ्गं गृह्णं सदा पातु वक्रतुण्डो महाबलः। गजक्रीडो जानुजङ्गो ऊरुमङ्गलकीर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदा वधू। क्षिप्रप्रसादनो बाहु पाणि आशा प्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तो ऋणाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत् स्थानं धूमकेतुः सदावतु। आमोदस्त्वग्रतः पातुः प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमा पुत्रो नैकृत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ता व्याधाव्ययां गजकर्णकः। कौबेर्यां निधिपः पायादीशान्यविषनन्दनः। दिवाव्यादेकदन्तं स्तु रात्रौ सन्ध्यासु य विघ्नहम्। राक्षसासुरबेतालग्रहपूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सात्वतमस्मृतिः। ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्ति तथा कुलम्। इव पुर्धनं च धान्यं च गृहं दारासु तान् सखीन्। सर्वायुधः धरः पौत्रान् मयूरेशो वतात् सदा। कपिलो जानुकं पातु गजाश्वान विकटोऽवतु। भूर्जपत्रे लिखेद्वेदं यः कण्ठे धारयेत् सुधीः। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जापेतु यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यश्चु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेदस्तु विजयं चाप्नुयात् ध्रुवम्। मारणेच्छोटनाकर्ष स्तम्भमोहनकर्माणि। सप्तवारं जपेत् एतद् नानामेकविंशतिः। तत्तत्फलम् आप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत् अविद्यन्नानियः। कारागृहगतं सद्यो राजा वध्यं च मोचयेत्। राजदर्शनवेलायां पठेतद्येतत् त्रिवारतः। स राजानां वंश नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन सविरितं। मुद्रलाय च ते नाथ माण्डव्याय महर्षये। मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं। न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित्। राक्षसासुरबेताल दैत्यदानवसम्भवाः। इति श्रीगणेशकवचं सम्पूर्णम्।